केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, ॐ त्रिविक्रमाय नमः, ॐ वामनाय नमः, ॐ श्रीधराय नमः, ॐ हृषीकेशाय नमः, ॐ पद्मनाभाय नमः, ॐ दामोदराय नमः, ॐ सङ्कर्षणाय नमः, ॐ वासुदेवाय नमः, ॐ प्रद्युम्नाय नमः, ॐ अनिरुद्धाय नमः, ॐ अधोक्षयाय नमः, ॐ नारसिंहाय नमः, ॐ अच्युताय नमः, ॐ जनार्दनाय नमः, ॐ उपेन्द्राय नमः, ॐ हरये नमः, ॐ श्रीकृष्णाय नमः, ॐ श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां मरोधेन ब्रह्मकर्मसमारभेः। ॐ भूः ॐ भुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यमं तत्सद्वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। रुद्राय नमः, ॐ अनघाय नमः, ॐ अजराय नमः, ॐ अमृत्यवे नमः, ॐ वीरवीराय नमः, ॐ ग्रामवासाय नमः, ॐ जनाश्रयाय नमः, ॐ आरोग्यकर्त्रे नमः, ॐ विश्वेशाय नमः, ॐ विश्वनाथाय नमः, ॐ हरीश्वराय नमः, ॐ भर्गाय नमः, ॐ रामाय नमः, ॐ रामभक्ताय नमः, ॐ कल्याणाय नमः, ॐ प्रकृतिस्थिराय नमः, ॐ विश्वम्भराय नमः, ॐ विश्वमूर्तये नमः, ॐ विश्वागाराय नमः, ॐ विश्वपाय नमः, ॐ विश्वात्मने नमः, ॐ विश्वसैन्याय नमः, ॐ विश्वध्येयाय नमः, ॐ कलाधराय नमः, ॐ प्लवङ्गाय नमः, ॐ कपिश्रेष्ठाय नमः, ॐ ज्येष्ठाय नमः, ॐ विद्यावनेचराय नमः, ॐ बालाय नमः, ॐ वृद्धाय नमः, ॐ यूने नमः, ॐ तत्त्वाय नमः, ॐ तत्त्वगम्याय नमः, ॐ प्रणवाय नमः, ॐ व्यापकाय नमः, ॐ अमलाय नमः, ॐ स्थिराय नमः, ॐ प्रांसुबीजाय नमः, ॐ पर्वतभेदनाय नमः, ॐ हेतुमते नमः, ॐ रक्षोघ्नाय नमः, ॐ पुण्डरीकाक्षाय नमः, ॐ शरणागतवत्सलाय नमः, ॐ जानकीशोकविनाशकाय नमः, ॐ लक्ष्मण प्राणदात्रे नमः, ॐ रक्षप्राण सहकराय नमः, ॐ पूर्णसत्त्वाय नमः, ॐ पीतवासवे नमः, ॐ दिनकरसमप्रभाय नमः, ॐ शक्तिनेत्रे नमः, ॐ पिङ्गरोम्ने नमः, ॐ श्रुतिगम्याय नमः, ॐ अनाथनिधये नमः, ॐ भगवते नमः, ॐ महा आयुरारोग्य ऐश्वर्य विद्या आनंद सौभाग्य संपद प्रदाताय नमः, ॐ महादेवाय नमः, ॐ मम देवाय नमः, ॐ महारक्षकाय नमः, ॐ मम रक्षकाय नमः, ॐ श्री आञ्जनेयाय नमः, ॐ आञ्जनेय परब्रह्मणे नमः। रक्ष मां रक्ष पाहि मां पाहि आञ्जनेय महाप्रभु।